आरम्भं करोतु महोदय। ओम वक्रतुंड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः महोदय। अस्तु, गतसप्ताहे वयं समासानां किञ्चित् अध्ययनं कृतवन्तः। तस्मिन् विषये एकः प्रश्नः आसीत्। पीताम्बरधृतः इति। तत्र धृतः इति वस्त्रस्य विषये अस्ति। यत् यस्य धारणं भवति तत् धृतः। समस्तपदं तु यः धृतः यः धारणं करोति तस्य विषये अस्ति। अतः धृतः इति एकं पदमेव स्वीकुर्मः चेत् वस्त्रस्य विषये अस्ति। पीताम्बरधृतः इति समस्तपदं स्वीकुर्मः चेत् व्यक्तेः विषये अस्ति। नमस्ते महोदय, पुनरेकवारं कृपया वदतु। गतसप्ताहे वयं चर्चां कृतवन्तः किल, पीताम्बरधृतः इति। तत्र धृतः इति पदं यदि स्वीकुर्मः, तत्पदं वस्त्रस्य विषये अस्ति। यत् यस्य धारणमस्ति तत् धृतः वस्त्रं। परन्तु समस्तपदं पीताम्बरधृतः, पीताम्बरं धृतः येन सह, तत्तु पीताम्बरधृतः व्यक्तेः विषये अस्ति। He by whom a yellow cloth was worn, एवं स्वीकुर्मः। तत्र बहुव्रीह्या बहुव्रीहि समस्तपदस्य सत्यं। षष्ट्यर्थ समानाधिक तृतीयार्थ समानाधिकरण बहु। धृतः पीताम्बरं that which is worn. It signifies the person, is it? धृतः इत्युक्ते न वस्त्रं, that which is worn. केवलं धृतः वस्त्रं, समस्तपदं पीताम्बरधृतः, it signifies the person who wears, who has worn, or by whom a yellow cloth was worn. एवं पीताम्बरं धृतं येन सह वा? आम्। राजश्री महोदय, इदानीमपि सम्यक् न अवगतं वा? न अवगतं महोदय, परन्तु I think other times, other places, I think we say if it signifies the person, it is not bahuvrihi. It will mean tatpurusha or karmadare. इदानीमपि एवमेव अस्ति समस्तपदं। Correct. So Dhrutaha there is not talking about the person as such. Pitambara Dharaha. Yadi Pitambara Dharaha इति स्वीकुर्मः चेत्, then Dharaha is the person. Then it is not Bahuvrihi. But Dhrutaha, this is talking about the Vastra. That is the difference. Pitambara Dharaha or Pitambara Dhrit.
Bhayakrut or Bhayankaraha. Same thing, right? So Bhayankaroti iti Bhayankaraha, Bhayankaroti iti Bhayakrut. एवमेव यदि पीताम्बरधृत् नो चेत् पीताम्बरधरः पीताम्बरं धरः इति पीताम्बरधरः, then that becomes a different type of samasa. परन्तु अत्र पीताम्बरधृतः अस्ति, तत्र केवलं धृतः इति पदं स्वीकुर्मः चेत् तत् वस्त्रस्य विषये अस्ति. महोदय, मम एकः प्रश्नः वर्तते. तत्र इतोपि मनसि एकं पदं स्फुरितं, पीताम्बरधरी इति. अतः गदा शङ्खी चक्री इति आगच्छति किल. गुणं यस्य अस्ति गुणी इति. पीताम्बरं यस्य अस्ति पीताम्बरधरी वा. मम प्रश्नः, एकं पुस्तकं दृष्टवान्, तस्य नाम विद्याधरी इति. पुस्तकस्य नाम शास्त्रपुस्तकमस्ति, तस्य नाम विद्याधरी इति अस्ति. अमेज़ान् मध्ये अपि लभ्यते. तद् दृष्ट्वा एव मनसि तादृशं स्फुरितं. प्रायः विद्याधरिन् इति प्रातिपदिकं भवेत्. तस्य विग्रहं किं भवति पश्यामः. अत्र तु विद्याधरः इति तदपि अस्ति. एकः स्वर्गवासी अस्ति विद्याधरः. विद्यां धरति इति विद्याधरः वा? तत्तु अस्ति, परन्तु पुराणे स्वर्गवासी एकस्य जन्तोः नाम. अस्तु अस्तु, अद्यापि किञ्चित् समासानाम् अभ्यासं कृत्वा अग्रे रघुवंशस्य श्लोकस्य अन्वयं कुर्मः. अद्य किञ्चित् दीर्घपदानां स्वीकृत्य तेषां विग्रहं कथं करणीयमिति पश्यामः. हर्ष महोदय, दृश्यते वा? आं महोदय. प्रयत्नं करोतु. प्रथमम् एकं वक्तुम् इच्छामि. अत्र कति पदानि सन्ति? त्रिभुवन गुरुः. त्रीणि पदानि सन्ति. अतः कतिवारं समासं कर्तव्यम्? द्विवारं. द्विवारं, सत्यं. कथं करोति तस्य विग्रहं? त्रिभुवन त्रयाणां भुवनानां भुवनानां समाहार. त्रिभुवन. तदनन्तरं समाहार द्विगुः. and guru. So त्रिभुवन गुरु. त्रिभुवनस्य गुरुः. षष्ठी तत्पुरुष. अत्र सत्यं वयम् एवमेव पठितवन्तः. अत्र तु केवलं त्रीणि पदानि सन्ति. यदि 5-6 इति पदानि सन्ति चेत् एवं रीत्या कर्तुं किञ्चित् कठिनं भवेत्.
अतः प्रथमं किं द्रष्टव्यम् इत्युक्ते समस्तपदस्य अर्थः कः? आम् समस्य पदस्य अर्थम् आश्रित्य यदि प्रथमं वयं त्रिभुवनस्य गुरुः इति विग्रहं कृत्वा तदनन्तरं त्रिभुवनम् इत्यस्यापि विग्रहं कर्तुं शक्नुमः. So आम् not necessary that we have to do it this order only. We can do the Tribhuvanasya Guru first and then आम् do the Vigraham for Tribhuvanam. Yadi आम् एवं कर्तव् karanam chet sulabham bhavet. So this order is not important. As long as we get to the meaning of the Samastapada, we can do the order either way. So for said, लघुपदम् अस्ति चेत् सुलभमेव, परन्तु यदि दीर्घपदम् अस्ति चेत् तादृशम् अपि कर्तुं शक्नुमः. आम् राजश्री महोदय, भवती प्रयत्नं करोतु. अधीत अधीत बहुशाकः. अर्थः कः? अर्थः यः बहवः शाकाः अधीतः. शाखानि नपुंसकलिङ्गं. सत्यं, बहूनि शाखानि सः अधीतः. अधीत बहवः नपुंसकलिङ्गं बहूनि. महोदय क्षम्यताम्, अत्र शाकः इति अस्ति, परन्तु शाखा इत्येव पदम् अस्ति किल? न अवगतं. स्त्रीलिङ्गं क्षम्यतां, न प्रश्नः न अवगतं महोदय. न मम प्रश्नः अस्ति, शाखा इत्येव पदम् अस्ति किल, तत्र तद् स्त्रीलिङ्गपदम् इव दृश्यते. न केवलं शाखा, न समस्तपदविषयं न वदन् अस्मि. सत्यं सत्यं. प्रयत्नं करोतु राजश्री महोदय. अधीत बहुशाकः, अधीतः बहुशाकः येन सह. अधीता अधीतः बहुशाकः येन बहुशाकः अधीतः. तदनन्तरं बहुशाखा अपि समस्तपदमस्ति किल? आम्. अत्र कति पदानि सन्ति? 3 पदानि सन्ति. अतः द्विवारं समासं कर्तव्यं, विग्रहं कर्तव्यम्. बहुशाकः, बहवः शाकः विशेषणपूर्वपद कर्मधारे. सत्यं. बहु एवमपि यथा भवती उक्तवती एवम् अर्थमाश्रित्य सुलभमस्ति. अधीतानि बहुशाखानि येन सह तृतीयार्थ समानाधिकरण बहुव्रीहि. तदनन्तरं बहूनि शाखानि बहुशाखानि एवं सुलभमस्ति. परन्तु वयम् एवं रीत्या पठितवन्तः. परन्तु मया यथा उक्तं एवमपि कर्तुं शक्नुमः, भवती यथा उक्तवती तथा अपि कर्तुं शक्नुमः. So whatever makes it easy to understand, do it that way. Both are correct. अस्तु महोदय, मम प्रश्नः तत्रैव वर्तते, बहवः शाकाः इत्येव आगच्छति किल? पुल्लिङ्गं वा? शाखा स्त्रीलिङ्गं. स्त्रीलिङ्गपदमस्ति किल, अतः बहवः अपि नास्ति. बह्वीः. शाखा बह्व्यः.
बह्व्यः सत्यम् बह्वी नदी नद्यौ नद्यः बह्वी बह्व्यो बह्व्यः शाखा इति भवान् पश्यति शाखा इति द्रष्टव्यम् शाखा स्त्रीलिङ्गं ब्राञ्च् अस्ति शाखः पुल्लिङ्गे अपि अस्ति नपुंसकलिङ्गे तु नास्ति पुल्लिङ्गं अस्तु शुद्धीकरोमि अस्तु शुद्धीकरोमि प्रश्नः राजश्री महोदय समस्तपदे शाखः स्त्रीलिङ्गमेव स्वीकुर्मः किमर्थं समस्तपदे शाखः अस्ति किमर्थम् इत्युक्ते हा, शाखा इति पदस्य हा, पूर्वपदम् अधीतविद्या पूर्वपदं ह्रस्वं भवति हा, शाखा अपि तदेकविषयमस्ति अत्र येन सह किमपि पुरुषस्य विषये वयं वदामः अतः पुल्लिङ्गरूपम् आगच्छति सत्यम् अभ्यासं कुर्मः नियमानाम् अभ्यासमपि कुर्मः सत्यम् नमस्ते महोदय अर्थं न अवगतं महोदय अधीत बहु शाखा वदतु राजश्री महोदय अर्थः कः ये अर्थः यः बहूनि न बहवः शाखा बह्व्यः शाखाः अधीतः यः पुरुषः बहूनि शाकानि अधीतः बह्व्यः शाखाः वेदशाखा इति अहं मन्ये किमपि विषयमस्ति तस्य बह्व्यः शाखाः सन्ति तेषां सः सम्यक् पठितवान् आं महोदय गट् प्रशान्त महोदय वदतु क्षम्यताम् अत्र प्रथमं तु बहुशाखाः इत्येव प्रथमपदं भवति किल बह्व्यः शाखाः बहुशाखाः अनन्तरं अधीताः बहुशाखाः येन अस्ति सत्यं सत्यम् इदानीमेव कुर्मः तदनन्तरं किमर्थम् अग्रे प्रशान्त महोदय मुख्यमंत्री कार्यालयः मंत्रिस्य कार्यालयः षष्ठी षष्ठी तत्पुरुष
तत्र and मुख्य एकनिमिषम् अस्तु वदतु मुख्यमंत्री मुख्य and मुख्य मंत्री विशेषण पूर्व पद कर्मधारय उत्तमम् कार्यालयः का- कार्यालयः मुख्यमंत्री कार्यालयः केवलं कार्यालयः केवल कार्यालयः कार्य you said for मुख्यमंत्री you didn't say for कार्यालय this is also समस्तपदम् कार्यालयः this one would be Shashti, like मुख्यमंत्री कार्यालयः no just कार्यालयः just कार्यालयः that is also समस्तपदं right कार्यालयः कार्यस्य आलयः कार्यस्य आलयः कार्यालयः षष्ठी तत्पुरुषः समस्तपदस्य मन्त्री अस्ति मन्त्री तत्र प्रातिपदिकं किम् मुख्यमंत्री मन्त्री पदस्य प्रातिपदिकं किम् न जानामि महोदय कोऽपि जानाति वा मन्त्रिन् मन्त्रिन् अतः षष्ठी विभक्तिः किं भवति त्रिणः मन्त्रिणः मुख्यमन्त्रस्य न मुख्यमन्त्रिणः कार्यालयः षष्ठी तत्पुरुषः मुख्यः मन्त्री मन्त्री मुख्यमन्त्री कार्यस्य आलयः कार्यालयः किमर्थम् मन्त्री मन्त्रिणो मन्त्रिणः अवगतम् हाँ महोदय धन्यवाद रोहिणी महोदय अपहृत प्रियपत्निकः पत्निकः अर्थः कः प्रियपत्निकः अपहृत अत्यन्तं प्रियपत्नी he whose wife is प्रियपत्नी अपहृत इत्युक्ते किम् अपहृत निजहृदय न अवगतम् आत्मार्थं न कोऽपि जानाति वा अपहृत इत्युक्ते अपहृतं अपहरणं भवति यस्य अपहरणं भवति यस्याः अपहरणं कस्य विषये अस्ति प्रसङ्गः अत्र रामस्य अपहृत टेकन अवे स्टोलन अपहरणम् अतः पदं दृष्ट्वा एव मनसि तत् चित्रम् आगतं पञ्चवट्याः चित्रम् आगतम् अस्तु कति पदानि सन्ति अत्र अपहृत प्रियपत्निकः त्रीणि पदानि अतः द्विवारं विग्रहं कर्तव्यम्।
अत्र प्रिय वदतु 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 प्रियपत्निकः यः यस्य पत्नी नो यः यः पत्नी प्रियः अस्ति न अत्र हि आङ्ग्लभाषया वदतु आङ्ग्लभाषया अर्थः कः he who has a beloved wife. No, you're not, you're missing the apahruta. You're only focusing on priyapatnika. Samasta padasya artha kaha? Samasta padasya artham he whose beloved wife has been Was stolen, taken carried. away. Yes. So prathamam यदि वयं समस्तपदस्य विग्रहं कर्तुम् इच्छामः चेत् किं भवति he whose wife was stolen, dear wife was stolen. Yes. एवमपि कर्तुं शक्नुमः नो चेत् प्रियपत्नीकः इत्यपि प्रथमं कृत्वा समस्तपदस्य अपि कर्तुं शक्नुमः. Whatever is easy for you. अपकृत प्रियपत्निकः अपकृत प्रियपत्निकः पत्नीकः are we talking about patni? We are talking about the one who his wife has been taken away. So what type of That samas? is about Bahuvrihi. So do the Bahuvrihi. अपकृत प्रियपत्निकः it is यस्य पत्नी यस्य पत्नी अपकृतम् यस्य प्रियपत्नी अपहृता. अपहृता यस्य प्रियपत्नी अपहृता then प्रियपत्निकः प्रियपत्नी कः that must be No, hold on. यस्य प्रियपत्नी अपहृत प्रियपत्निकः सत्यं. तत्र समस्तपदं किम् अस्ति? प्रियपत्नी अस्ति. प्रियपत्नी केवलं प्रियपत्नी अस्ति. प्रियपत्नी is विशेषण पूर्वपद. विग्रहं किम्? प्रियः पत्नी पत्नी स्त्रीलिङ्गमस्ति. See, he who's beloved wife is stolen. So now we are doing the vigraha for beloved wife. क्लेशः कुत्र अस्ति? प्रियः पत्नी. So you said first yasya priya patni apahruta. Fine. Now we are only left with priya patni.
And you also said Visheshana Purvapada Karmadharaya. So what will it be? What will be the Visheshanam? Atra Visheshyam kim? Vishesham Priya. Priya. Visheshyam. Vishesham is Patni. Patni. So Priya, how will you do the Visheshanam? Priya Patni. That's all. Priya. Patni. Now put this in the format we studied. Oh. बहुव्रीहि तस्य शैली एका अस्ति किल? महोदय प्रश्नः झटिति लघुप्रश्नः। Yeah. तत् अन्य पद्धतिः तत्र प्रिया पत्नी प्रिया च सा पत्नी वा? Your voice broke up. पुनः वदतु. अन्य पद्धतिः अस्ति किल तत्र कर्मधारयस्य प्रिया च सा पत्नी वा? प्रिया च सा पत्नी च. ओ अस्तु। चकारस्य द्विवारम् आगच्छति चकारः. सेम् लैक् द्वन्द्व, परन्तु अत्र तत् शब्दम् अपि आगच्छति. द्वन्द्वसमासे रामः च लक्ष्मणः च रामलक्ष्मणौ. अत्र केवलं चकारः आगच्छति. प्रिया च सा पत्नी च. सो इट्स नॉट जस्ट प्रिया च पत्नी च, प्रिया च सा पत्नी च. सो द tat shabda will also come. So that is the difference between dvandva and visheshana purvapada karmadhara in the vigraha. बहुव्रीहि करोतु महोदय. यस्य प्रियपत्नी अपकृतम् अस्ति। चिन्ता नास्ति. कोऽपि प्रयत्नं करोति वा? अन्य कोऽपि? प्रियपत्नी अपहृता प्रियपत्नी यस्य सः. शैली अपि अस्ति. राजश्री महोदय भवती वदतु किमपि. तदेव महोदय. तदेव वा? अस्तु. एतत् स्मरतु रोहिणी महोदय. साधारणविग्रहं लौकिकविग्रहवाक्यम् एतत्तु शैली अस्ति. एवं किमर्थम् अन्ते पत्नी ककारः अस्ति? नियमः यथा स्त्रीलिङ्गे उत्तरपदं स्त्रीलिङ्गे अस्ति चेत् बहुव्रीहौ कप्रत्ययस्य प्रयोगः भवति किल. सत्यं. सर्वे स्मरति इति चिन्तयामि. स्मरन्ति इति. रामनारायण महोदय. एकक्षणं प्रशान्त महोदय पृच्छतु. अत्र कर्तुं शक्नोमि अपहृत पत्नी कः. So without using priya. कथं कर्तुं शक्नोमि. कथं no. So cannot remove a pada that is already in between. एवं न कर्तुं शक्नुमः. We cannot say अपहृता patni yasya saha, because the patni also has a visheshanam, priya patni. एवं न कर्तुं शक्नुमः. That will become incorrect. रामनारायण. महाराज प्रियसखः तत्र महा इति अनन्तरं राज अनन्तरं प्रिय अनन्तरं सकः
अतः चत्वारि पदानि सन्ति अतः प्रायः समस्तपदत्रयं आगन्तुं शक्नोति प्रथमं महत् राजा महान् राजा महाराजः महान् राजा महाराजः इति प्रथमं पदम् अनन्तरं प्रियसखः तत्र सखिं सखा प्रियः सखा प्रियसखा तत्र अपि प्रथमं तु एतत् पूर्णतया वदामि महान् राजा महाराजः तत्र विशेषणपूर्वपदकर्मधारयः अनन्तरं प्रिया सखा तत्रापि विशेषणपूर्वपदकर्मधारयः अनन्तरं महाराजप्रियसखः तत्र महाराजस्य प्रियसखः तत्र तु षष्ठी तत्पुरुषः उत्तमं प्रश्नः अहम् एवं कृतवान् महाराजस्य प्रथमं अर्थं किमित्युक्ते अर्थम् एवमेव अस्ति कोऽपि राजा अस्ति तस्य अन्य कोऽपि प्रियसखः अस्ति अतः महाराजस्य प्रियसखः एवमपि कर्तुं शक्नुमः अत्र महान् राजा महाराजः रूपमेवं किमर्थम् एवमस्ति किमर्थम् इत्युक्ते तत्र राजा इति पदं तत्र तद् पृथक् रूपेण तत् तिष्ठति यदा तस्मात् पूर्वं महा इति पदम् आगच्छति चेत् आकारस्य प्रयोगः भवति नत्वस्य लोपः भवति अनन्तरं राजा इति पदं राजः इति भवति उत्तमं राजा इति नकारान्तपदमस्ति राजन् इति प्रातिपदिकमस्ति समस्तपदे किमपि राजा इत्यस्य पूर्वं किमपि अन्यं पदम् आगच्छति चेत् समस्तपदे अकारान्तरूपं धारयति राजन् इति राजा इति इत्यस्मिन् रूपे परिवर्तनं भवति तदनन्तरं महान् इत्यत्र नकारः अस्ति समस्तपदे नकारस्य लोपः अस्ति एषः नियमः सर्वेभ्यः अवगतं किल तदनन्तरम् अत्र सखिन् इति पदं परन्तु समस्तपदे सखा समस्तपदे सखा इति भवति सखः इति भवति प्रियसखः सखः एव भवति एवमेव एतादृशमेव यथा राजा इति समस्तपदे राजः भवति सखा इत्यस्य समस्तपदे सखः इति भवति एतत् स्मर्तव्यं सर्वत्र एवमेव अस्ति अवगतं वा सर्वेभ्यः पुनः एकवारं सखा यदि सखा अस्ति तस्मात् पूर्वं किमपि अन्यं पदमस्ति समस्तपदे सखः इति भवति just like raja becomes rajah sakha in the samastapada becomes sakhah that is the niyama बहुविध पुस्तके तद् दत्तमस्ति महोदय अस्तु अहम् अग्रिम कक्षायां पृथक् दर्शयामि सखा सखिन् पदस्य किं भवति इति अवगतं वा सर्वेभ्यः शारदा महोदय शारदा महोदय अस्ति वा
क्षीरसमुद्रराजतनया क्षीरसमुद्र कस्य विषये अस्ति? लक्ष्मी कस्याः? तस्याः लक्ष्मेः विषये। क्षीरसमुद्रराजतनयाः तनया क्षीरसमुद्रं समुद्रः पुल्लिङ्गम्। समुद्रः क्षीरं क्षीरं प्रथमं क्षीरसमुद्रं विशेषणपूर्वपदकर्म बिफोर यू जंप इनटू दैट, समस्तपदस्य अर्थः कः? बहुव्रीहि No, no. refers to Now, what is the meaning of the samasta padam, the entire padam? padam daughter of the king of the ocean of milk. Daughter of king of astu. Daughter of the king of the ocean of the milk. एवं चिन्तयामः चेत् विग्रहं कर्तुं सुलभं भवति। प्रथमम् अर्थं अवगन्तुं प्रयत्नं करोतु। इदानीं करोतु। क्षीरसमुद्रस्य राजा क्षीरसमुद्रस्य राजा राजन् शब्दस्य राज्ञः तनया क्षीरसमुद्रस्य राज्ञः तनया No. No, wait. If you do Kshira Samudra Raja, then it will be like Maharajaha. So if there is anything before Raja, it will convert into Akaranta Padam. So Kshira Samudra Rajasya Tanaya. Okay. Then do Kshira Samudra Raja. Rajaha. क्षीरसमुद्र राज्ञः राजः राज्ञः न राजा क्षीरसमुद्रं क्षीरस्य समुद्रं पुल्लिङ्गं क्षीरस्य समुद्रः क्षीरसमुद्रः उत्तमं क्षीरसमुद्रस्य राजा क्षीरसमुद्रस्य राज्ञः तनया No. See, Mahan Raja. So, if there is anything, a Visheshana in front of Raja in a Samastapada, the Samastapadam will become Akaranta. So, Rajasya, it will not be Rajnyaha. क्षीरसमुद्रस्य राज्यस्य तनया सत्यं क्षीरस्य समुद्रः क्षीरसमुद्रः क्षीरसमुद्रस्य राजा क्षीरसमुद्रराजः क्षीरसमुद्रराजस्य तनया क्षीरसमुद्रराजतनया उत्तमं सर्वत्र षष्ठी तत्पुरुषः एव भवती एवं कृतवती प्रथमं क्षीरसमुद्रराजस्य तनया कृतवती. This is also correct, and I think this is the better way to do it. This is more easy to understand, to do this first and then do the other padas. Uttamam. Atra prashnaः सन्ति वा? Tanaya
तनया पुत्री धन्यवाद। लक्ष्मीदेवी। अस्तु अस्तु श्लोके समस्तपदानि सन्ति। विग्रहं कुर्मः। कः कर्तुम् इच्छति? राजश्री महोदय, भवती प्रयत्नं करोतु। निरपेक्षं मुनिं शान्तं निर्वैरं समदर्शनम् अनुव्रजाम्यहं नित्यं पूये येति अङ्घ्रि रेणुभिः। श्रुतवती वा एषः श्लोकः, एतं श्लोकं? न महोदय। कोऽपि श्रुतवान् वा? बहु सुन्दरश्लोकः। उद्धवगीता इति श्रुतवती वा इतः पूर्वम्? आं महोदय। यथा भगवद्गीता अस्ति, भगवद्गीता तु कृष्णेन अर्जुनाय दत्तमस्ति कुरुक्षेत्रे। एवमेव उद्धवः अपि कृष्णस्य सखा मन्त्री अपि अस्ति इति अहं चिन्तयामि, सम्यक् न स्मरामि। यदा आम् मन्त्री अपि अस्ति किल? आम् यादवकुले सः अपि अस्ति। यदा श्रीकृष्णः अवतारणपरिसमाप्तं करोति, कर्तुं गच्छति, तस्मिन् समये सः जानाति इदानीं मम समयः अभवत् अत्र भूमौ, मम अवतारसमाप्तिः अपि भवति। तस्मिन् समये उद्धवं वदति, अहं गच्छामि, मम अवतारसमाप्तिः भवति, भविष्यति इति। तस्मिन् समये उद्धवः पृच्छति, भवान् यदि भूमौ नास्ति चेत् सर्वेषां कृते किं बोधयति इति। सा बोधना एव उद्धवगीता अस्ति। यथा भगवद्गीता कुरुक्षेत्रे कृष्णेन दीयते, उद्धवाय उद्धवगीता इति दीयते। श्रीमद्भागवते इति अस्ति। श्लोकस्य अर्थः बहु सुलभम् अस्ति। अत्र भक्तः कथमस्ति, कीदृशः भक्तः मम प्रियः इति भगवान् वदति। निरपेक्षमस्ति तस्य, सः मुनिरूपेण अस्ति, तस्य शान्तमस्ति, निर्वैरमस्ति, समदर्शनमस्ति। एतादृशभक्तम् अहं नित्यम् अनुव्रजामि। अनुव्रजामि इत्युक्ते अनुसरामि। एतादृशं भक्तम् अहं नित्यम् अनुसरामि। किमर्थम् अनुसरामि? तस्य अङ्घ्रिरेणुभिः अहं पूयेय। अङ्घ्रि इत्युक्ते पादयोः। पादम्, अङ्घ्रि पादम्। भक्तस्य पादरेणु, रेणु इत्युक्ते धूलि, पादधूलि। भक्तस्य पादधूलिना अहं पवित्रं भवामि इति मत्वा अहं तं भक्तं सर्वदा नित्यम् अनुसरामि इति वदति। उत्तममस्ति किल श्लोकम्? कुत्रापि भगवान् वदति वा अहं भक्तम् अनुसरामि इति? श्लोकस्य अर्थः अवगतं वा? अर्थम् अवगतं वा सर्वेभ्यः?
महोदय पुनः वदतु महोदय महोदय। पू इति धातुः अस्ति, तस्य पूयेय पूयेय इत्युक्ते अहं पवित्रं भवामि। कः वदति? भगवान् कृष्णः वदति अहं पवित्रं भवामि, भक्तस्य पादधूलिना अहं पवित्रं भवामि। आ, कदा कथम् अहं भक्तस्य पादधूलिना पवित्रं भवामि? आ, भक्तं यदि नित्यम् अहम् अनुसरामि, अहं भक्तं सर्वदा अनुसरामि, आ, आ, यत् यतः तस्य पादधूलिः मां पवित्रं करोति। परन्तु कीदृशः भक्तः? सः निरपेक्षः अस्ति, मुनिः अस्ति, शान्तः अस्ति, निर्वैरः अस्ति, समदर्शनः अस्ति। एतादृशभक्तः अस्ति चेत् तम् अहं सर्वदा आम्, आम्, अनुसरामि. So I will follow the bhakta who has these qualities. I will go behind the bhakta who has these 5 qualities, so that the pada dhuli from his feet will touch me and make me pavitra. So Bhagavan is saying, I will become pavitram by the touch of the bhakta's pada dhuli. भिन्नमस्ति। साधारणतया भक्तः पवित्रं भवति देवस्य पादधूलिना, परन्तु अत्र व्यतिरेकमस्ति। भगवान् एव वदति अहं भक्तस्य पादधूलिना पवित्रं भवामि इति। अवगतं महोदय, धन्यवादः। सर्वेभ्यः अवगतं वा? आम्। राजश्री महोदय, अत्र समस्तपदानि कानि? निरपेक्षं, निर्वैरं, समदर्शनम्, अनुव्रजामि इति समस्तपदम्। न अनुव्रजामि। न समस्तपदं न, क्रियापदम्। व्रजामि क्रियापदम्, अनुव्रजामि। So that will be the what? Pradi. Pradisam. No. किं? अनुसरति इति तदपि क्रिया। उपसर्गः महोदय। उपसर्गः, क्षम्यताम्, उपसर्गः। अनुव्रजामि अहं नित्यम्। अत्र पूयेय इत्यस्य पू इति धातुः अस्ति। पू इति धातोः विधिलिङ्ग् आत्मनेपदिरूपम् उत्तमपद उत्तमपुरुष एकवचनम्। अहं पवित्रं भवामि इति अर्थः। पूयेय इति। अङ्घ्रिरेणुभिः, तदपि समस्तपदम्। अङ्घ्रिरेणुः समस्तपदम् अस्ति किल? आम्। निरपेक्षं किं भवति? निरपेक्षं अभावः अस्ति, अनपेक्षम्। अपेक्षस्य अभावः तो निरपेक्षम्। परन्तु अत्र कस्य विषये अस्ति निरपेक्षं? भक्तस्य। सो नै समासः वा किमपि अन्यः समासः वा? निरपेक्षम् इत्युक्ते नै समासः नास्ति महोदय।
अव्ययी भाव समास अव्ययी भावः कथं? निर् इति आगच्छति हा, अतः बहुव्रीहिः अपेक्ष न वा? हम्म? बहुव्रीहिः न भवेत् वा? न अपेक्षं न विद्यते अपेक्षं यस्य सः न तदपि विद्यते भवितुम् अपेक्षा यस्य सः हा, न भवति वा? तत्र तदपि अनपेक्षं भवति। अपेक्षा अनपेक्षा परन्तु अत्र निर् अस्ति। अपेक्षा इत्युक्ते एक्स्पेक्टेशन् करेक्ट, one who has no expectations. अनपेक्षा इत्युक्ते निरपेक्षा इत्युक्ते विदौट् एक्स्पेक्टेशन् Correct. बहुव्रीहि भवति महोदय न अहमपि विद्यते अपेक्षः यस्य सः अपेक्षा न न विद्यते अपेक्षा यस्य सः। एवमेव अहमपि चिन्तितवान्, न विद्यते अपेक्षा यस्य सः तम्। परन्तु वयं अनपेक्षं वदतु। नै बहुव्रीहौ वयं यत् उदाहरणानि दृष्टं वयं तत्र न इति एव भवति किल निर् इति निरिति नास्ति इदानीं। अव्ययी भाव समास एकं निर् अव्ययी भाव भवति वा? अहं न जानामि निर् मक्षिकायाः अभावः लैक् दट् मक्षिकायाः अभावः निर्मक्षिका निर्मक्षिकम्। अपेक्षायाः अभावः निरपेक्षं वा? परन्तु निरपेक्षं तत्र अव्ययमस्ति। अहं बहुव्रीहि इति चिन्तितवान्। रामनारायण महोदय, भवान् जानाति वा यदि नै बहुव्रीहे निर् इति अपि आगन्तुं शक्नोति वा इति? प्रायः न महोदय, परन्तु अहं पुस्तके पश्यन् अस्मि। अस्तु, समदर्शनम् एतस्य तत्र अस्ति महोदय, पुस्तके अस्ति। तद् नै बहुव्रीहि नास्ति, परन्तु प्रादि बहुव्रीहि इति दृश्यते। निर्गता दया यस्मात् सः निर्दयः, निर्गतम् अपत्यं यस्मात् सः निरपत्यः, निर्गता करुणा यस्मात् सः निष्करुणः इति। प्रादि बहुव्रीहिः इति अपि अस्ति वा किमपि? प्रायः अस्ति। प्रादि बहुव्रीहि। विग्रहं किं भवति? निर्दयः इति पदम् अस्ति चेत् निर्गता दया यस्मात् सः, अनन्तरं निर्गतम् अपत्यं यस्मात् सः निरपत्यः। अस्तु, प्रायः निर्गता अपेक्षा यस्य सः निरपेक्षः तम्। निर्गता अपेक्षा यस्य सः यस्मात् सः। पञ्चमी एव वा तत्र? प्रादि बहु निर्गता। हर्ष महोदय, भवती जानाति वा प्रादि बहुव्रीहि इत्यस्य विषये? न महोदय।
तत्र सर्वत्र पञ्चमी एव वा महोदय? आं महोदय, तादृशमेव दृश्यते। सर्वत्रापि पञ्चम्याः उपयोगमेव अस्ति, अत्र उपयोगः एव अस्ति। निर्गता अपेक्षा यस्मात् सः। आम्। अहम् अर्थं जानाति, तस्मात् अहं चिन्तयामि यस्मात् सः। निर्गता अपेक्षा इत्युक्ते किं? निर्गता अपेक्षा यस्मात् सः इत्युक्ते From one whom expectation has left. Left, yeah. ओ एवं वा? It goes away, like. ओ अस्तु। एवं चेत् निर्वैरमपि एवमेव किल? निर्गता वैरं यस्मात् सः वा? तम्। आं महोदय। अस्तु, सत्यं। नैबहुव्रीहौ तु निर् इति नागच्छति, आ अथवा अन् एव आगच्छति, सत्यम्। प्रादिबहुव्रीहिः वा तस्य नाम? आम्। सर्वत्र निर्गता एव वा? आं महोदय, सर्वत्र निर्गतः अथवा निर्गता इति अथवा निर्गतम् इति वचनं लिङ्गमनुसृत्य अस्ति। अस्तु अस्तु, we learned a new samasa. महोदय, तत्रापि पुटसंख्या समस्तपद समासपुस्तकस्य पुटसंख्या 53 अस्ति। अस्तु, धन्यवादः। So he from whom Apeksha has left, he from whom Vairam has left. Astu. Samadarsanam kim bhavati? विशेषण पूर्वपद कर्मधारय। विग्रहं किं भवति? समं दर्शनं वा? भक्तस्य विषये अस्ति किल? एतदपि बहुव्रीहि एव अहं चिन्तयामि। समदर्शनम्। समं दर्शनं यस्य सः न भवति वा? आं महोदय, भवितुमर्हति। समं दर्शनं एवमेव अहं लिखितवान्। समं दर्शनं यस्य सः, he who has equal, he who looks at everything in the same way. अंघ्रिरेणुभिः। अंघ्रिरेणुः, अंग्रेः रेणुः, अंग्रेः षष्ठी। पादद्वयमस्ति किल? अंग्रयोः वा? इकारान्त अंघ्रयोः रेणुः, अंघ्रिरेणुः। रेणुः तैः। तैः, सत्यम्, उत्तमम्। एतादृशं श्लोकं भगवद्गीतायामपि अस्ति, समानार्थश्लोकम्। अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथः सर्व भवति पठतु।
अनपेक्ष सुचिर्दक्ष उदासीनो गतव्यतः सर्वारंभ परित्यागी यो मद्भक्त समे प्रियः। समानार्थः। सः सात्विक राजस तामस भक्तानां विषये भगवान् वदन् अस्ति। सत्यम्। अत्र किञ्चित् भिन्नमस्ति। अत्र केवलं एतादृशभक्तः मम प्रियः इति वदति, परन्तु अत्र तु न तु सः केवलं प्रियः, अहं तम् अनुसरामि, तस्य पादधूलिना अहं पवित्रं भवामि इत्यर्थे किञ्चित् अर्थः भिन्नः, परन्तु सदृशमेव। अस्तु, प्रश्नाः सन्देहाः सन्ति वा? हू इति धातुः किञ्चित् स्मरणे स्थापयतु, अद्यतन श्लोके अपि आगच्छति। हर्ष महोदय, भवती प्रयत्नं करोति वा? आम्। कैलासगौरं वृषमारुरुक्षोः कैलासगौरं वृक्षमारुरुक्षोः पादार्पणानुग्रह पुष्टम् अवेहि मां किङ्करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम्। द्वितीयं पदं पुनः पठतु। वृक्षमारुरुक्षोः। वृषमारु आरुरुक्षोः, वृषं वृक्षं न वृषं। वृषमारु वृषमारुरुक्षोः। तृतीयं पदं पादार्पणानुग्रह पुष्टम्। पादार्पणानुग्रहपूतपृष्ठम्। एतत् पदं किङ्करमष्टमूर्तेः। किङ्करम् अष्टमूर्तेः। एतत् कुम्भोदरम्। अन्तिमं पदं निकुम्भमित्रम्। एतत् पदं नाम नाम। सर्वं पठतु। कैलासगौरं वृषमारुरुक्षोः पादार्पणानुग्रह पृष्ठम् अवेहि मां किङ्करम् अष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम्। कैलासगौरं वृषमारुरुक्षोः पादार्पणानुग्रहपूतपृष्ठम् अवेहि मां किङ्करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम्। एतस्मात् पूर्वं किम् अभवत् कथायां? गतकक्षायां वयं किं दृष्टवन्तः? न जानामि अहं। भवती न अहं न चिन्ता नास्ति, कोऽपि गतवती। गतकक्षायां वयं किं पठितवन्तः? दीपस्य दिलीपः सिंहं नन्दिनीं आक्रमणं कृतवान् सिंहः। तदनन्तरं यदा दिलीपः तस्य मारितुम् इच्छति, तस्य हस्तः तत्रैव स्थगितः भवत्। तत्पश्चात् तदेव तदनन्तरं प्रशान्त् महोदय, भवान् स्मरति वा?
सिंहम उक्तवान् हाँ परन्तु न संग्रामी हाँ कः उक्तवान् न न सिंहः वक्तुम् आरब्धवान् he started to speak किं सः उक्तवान् इति अत्र अस्ति हाँ एतत्तु सिंहः वदति दिलीपम् एतत् वदति किं वदति सः वदति भवान् मां जानीहि जानीहि इत्युक्ते ज्ञातव्यम् सत्यं मां जानातु अहं सामान्यसिंहः न भवती पठतु क्षम्यताम् ओके अहं निकुम्भस्य मित्रं कुम्भोदरः अस्मि यदा शङ्करः वृषभवाहनम् आरोढुम् इच्छति तस्मिन् समये मम पृष्ठभागे पादं स्थाप्य ततः आरोहति ततः आरोहति एवं मम पृष्ठं पवित्रम् अर्थः कः अर्थः सिंह वदति अहं सामान्यसिंह न अस्मि तस्य नाम किम् सिंहस्य नाम कुम्भोदरः अस्ति सः निकुम्भस्य मित्रम् अस्ति सः वदति देवशङ्करः यत् समये वृषभस्य उपरि आरोढुम् इच्छति तस्मिन् समये सः कुम्भोदरस्य पृष्ठभागे पादं स्थापितवान् तदनन्तरं वृषभस्य पृष्ठभागे आरोहति तदा मम पृष्ठभाग पवित्र शङ्करस्य पादस्पर्शनेन मम पृष्ठभागं पवित्रं भवति सर्वेभ्यः अवगतं वा प्रशान्त महोदय अवगतं वा अस्तु सन्धिविच्छेदं करोतु ओके कैलासगौरं वृषभम् इत्यस्य पर्यायपदमस्ति वृषम् ओके वृषभमारु आरुरुक्षोः नूतनं पदमस्ति आरुरुक्षोः तदा सन्धि नास्ति अत्र सवर्णदीर्घसन्धि वृषभ आरुरुक्षो न कथं वृषम् आरुरुक्षो सन्धि नास्ति किल नास्ति ओके पाद अर्पण सवर्णदीर्घसन्धि पाद अर्पण अनुग्रहः तदेव अपि सवर्णदीर्घसन्धि अनुग्रह किङ्करम् अष्टमूर्ते I think it's just किङ्करम् कथं किङ्करम् अष्टमूर्तेः Kinkaram means it's a ma is a halanta. So Ashtamurti. So it's just
what we got अस्तु it from. अस्तु क्षम्यतां प्रथमं वयं पदविच्छेदं कुर्मः कैलासगौरं कैलासगौरं वृषं वृषम् आरुरुक्षोः पा पादार्पणः पादार्पण पादार्पण अनुग्रह अनुग्रह पूत पूत पृष्ठं. So it's समस्तपदं नास्ति. समस्तपदं हाँ, पादार्पण अर्पण अनुग्रह पूत पृष्ठं पृष्ठं. पञ्चपदानि सन्ति पञ्चपदानि सन्ति. पाद अर्पण अनुग्रह पूत पृष्ठम् अवेहि अवेहि इति क्रियापदमस्ति जानीहि इत्यर्थः रैट्. तु मां किङ्करं किङ्करम् अष्ट किङ्करं किङ्करम् अष्टमूर्तेः अष्ट कुम्भोदरं नाम निकुम्भमित्रं. निकुम्भमित्रं सत्यं कैलासगौरं वृषम् आरुरुक्षोः पाद अर्पण अनुग्रह पूतपृष्ठम् अवेहि मां किङ्करम् अष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम् महोदय अत्र किङ्करम् इति मा हलन्त रैट्? सत्यम् एतत् दृष्ट्वा सन्धिविच्छेदम् ओके सो वृषम् आरुरुक्षो इट्स् अ सवर्ण दीर्घ सन्धि. कथं दिस् इस् वृषं क्षम्यताम् हलन्त हलन्त then it's not a sandhi. क्षम्यतां वृषमा न वृषं तो सन्धि नास्ति तत्र. पाद अर्पण सो सवर्ण दीर्घ सन्धि. अर्पण अनुग्रह तत्र अपि सवर्ण दीर्घ सन्धि. पूतपृष्ठं तत्रापि किङ्करं हलन्त अस्ति ओके देन कुम्भोदरं नाम निकुम्भमिद. ओके सो कैलासगौरं मां कुम्भोदरं तत्र अनुस्वारसन्धिः अस्ति. कुम्भोदरम् इत्यत्र सन्धि अस्ति वा? कुम्भ अधिकम् उदरं सो इट्स् गुणसन्धि. कुम्भ उदरं गुणसन्धि उत्तमम् अस्तु अग्रे किम्? ओके प्रतिपदार्थ कैलासगौरं वृषं किङ्करम् कैलासगौरम्. ओके कैलासगौरं कैलास इत्युक्ते पर्वतः. कैलासपर्वतः गौर श्वेत शुभ्र श्वेतः श्वेतं शुभ्रम् अतः कैलासगौरम् सो इट्स् कैलासगौरम् इत्युक्ते किम्? इट्स् अ पुल्लिङ्गपद. पुल्लिङ्गपदं कैलासगौर पुल्लिङ्गपद अकारान्त पुल्लिङ्ग कैलासगौर शब्द द्वितीया विभक्ति एकवचनम्. अर्थः कः? अर्थः कैलास गौरं कैलास इति पर्वत शुभ्र कैलासं
और श्वेत कैलास पर्वतम कैलासस्य वर्णः कः? गौर शुभ श्वेत श्वेतः। अतः श्वेत कैलासः श्वेतः। वैट् लैक् कैलास। ओके समासः अस्ति किल? समास कैलासः उत्तरपदविशेषणमस्ति गौर अस्तु, अग्रे यदा समासस्य विषये पश्यामः तस्मिन् समये वदतु। श्वेतवर्णं कैलासवत् शुभ्रम्। अस्तु, वृषं वृषम् इट्स मकारान्त अकारान्त वृष। वृष ओके वृष सो वृष अकारान्त पुल्लिंग वृष शब्दः द्वितीया विभक्ति एकवचनम् वृषभम् इति वृषभं वाहनम् वाहनम्। आरुरुक्षोः एकक्षणं वृषभम् क्षम्यताम्। अत्र अहं वक्तुमिच्छामि, पश्यतु, अवेहि इति क्रियापदमस्ति। सिंहः वदति अवेहि, माम् अवेहि, मां जानातु। मां जानातु, अहं कुम्भोदरः इति मम नाम, अहं निकुम्भस्य मित्रम् अस्मि, किङ्करम् अस्मि, अष्टमूर्तेः किङ्करम्। किङ्करम् इत्युक्ते किङ्करः। किङ्कर मीन्स पत्थर किङ्कर that means गणः सेवकगणः। सेवकगणः किङ्करः इत्युक्ते सेवकः। सेवकगणे एकः सेवकः। सो सः वदति अहं कुम्भोदरः अस्मि, निकुम्भस्य मित्रमस्मि, किङ्करमस्मि। अष्टमूर्ति इत्युक्ते कः? अष्टमूर्ति जानामि महोदय। कोऽपि जानाति वा अष्टमूर्तिः कः इति? अष्टवसुनः शिवस्य अन्यनाम अस्ति। शिवपुराणे अस्ति। अहम् अग्रे वक्ष्यामि मूर्तिः अष्टमूर्तयः के इति। अष्टमूर्तेः किङ्करम् अस्मि, शिवस्य सेवकः अस्मि अहम्। मम पृष्ठं पूतम् अस्ति। पृष्ठम् इत्युक्ते पृष्ठभागः मम पृष्ठभागः भागं पूतमस्ति। पूतम् इत्युक्ते पवित्रमस्ति। पवित्रमस्ति। कथं पवित्रमस्ति? पादार्पण अनुग्रहेण। यदा शिवः मम पृष्ठभागे पादं स्थापयित्वा नन्दिं आरोहति, बिकास् of that padaspasha, my prushthabhagam has become pavitram ityartha. So kada Shivaha tasya kumbhodarasya prushtabhage padam stapayati vrusham arurukshoho. So vrusham vrishabham आरोहण समये
ईदृशं वृषं कैलासगौरं वृषं श्वेतवर्णं वृषं यस्मिन् समये शिवः श्वेतवर्णं वृषभम् आरोहणं कर्तुम् इच्छति तस्मिन् समये मम पृष्ठभागे पादं स्थापयति तद्वारा मम पृष्ठभागं पवित्रं भवति एतादृशम् अहम् अस्मि मम नाम कुम्भोदरः अस्ति अहं निकुम्भस्य मित्रमस्मि शिवस्य अहं सेवकः सेवा अस्मि एतत् सर्वं भवान् जानातु श्लोकस्य अर्थः अवगतम् इदानीं करोतु आरुरुक्षोः नूतनपदमस्ति आरुरुक्षोः सो हा, स आ उपसर्ग हा, आरोहति सो रुः धातु उत्तमम् गुरु वृक्षः हा, वृक्षोः वृक्षोः षष्ठी विभक्ति षष्ठी विभक्ति कस्य पदस्य षष्ठी ओः आगच्छति तस्य गुरु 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 शब्दस्य गुरु अतः सो रुक्षु रुक्षु आरुरुक्षु उत्तमम् आरुरुक्षु इति प्रातिपदिकम् पुल्लिङ्ग एक मिनट okay no my battery is low अस्तु okay so ukaranta pullinga amaru rukshu पदस्य षष्ठी एकवचनम् आरोढुम् इच्छतः इच्छतः अत्र okay इच्छतः कीदृशं पदमस्ति अतः प्रत्यय प्रातिपदिकं किम् इच्छ प्रातिपदिकम् इच्छति इच्छति so it's अतः प्रत्यय इच्छत इच्छत् षष्ठी एकवचनम् इच्छत् okay इच्छत अत्र क्रियापदं नास्ति हाँ इच्छति इच्छतः इच्छन्ति इति अपि अस्ति क्रियापदं नास्ति हाँ इच्छतः षष्ठी एकवचनम् इच्छत् इति प्रातिपदिकम् right okay पाद अर्पण अनुग्रह पुत पृष्ठम it's पृष्ठ is pullinga अकारांत पुल्लिंग पाद अर्पण अनुग्रह पुत पृष्ठ प्रातिपदिकम द्वितीया विभक्ति एकवचनम सत्यं so पादैः no not पादैः पाद means पादयोः अर्पण I don't know इति स्वीकरोतु हाँ स्थापना पादयोः स्थापन अनुग्रहेण पृष्ठं भागं पवित्रं भवति कस्य कस्य किं पवित्रं भवति पृष्ठभागः मम शरीरस्य पृष्ठभागः कस्य पृष्ठभागः किङ्करस्य और कुम्भोदरस्य पृष्ठभागं कथं किं भवति तस्य पृष्ठभागं
पृष्ठभागे कुम्भोदरस्य पृष्ठभागे शङ्करं पा पा शङ्करस्य पादयोः पवित्रं भवति। सत्यं सत्यम्। अर्पण इत्युक्ते प्रापण, प्राप्तिः, न्यासः, अनुग्रहः, प्रसादः वयं जानीमः। पूतः पवित्रः, पृष्ठं शरीरस्य पश्चिमभागः। यस्य पृष्ठभागं शिवस्य पादस्पर्शनेन स्पर्शनन्यासेन पवित्रम् अभवत् तम्। अत्र पश्यतु, द्वितीया विभक्ति अस्ति। वयं कुम्भोदरस्य विषये वदामः किल। दीर्घपदमस्ति, अतः समस्तपदमस्ति। अतः कीदृशः समासः भवेत् अत्र? ओके, बहुव्रीहि समासः। बहुव्रीहि समासः। He whose back has become pavitra by Shiva stepping on him or putting his foot on his back. एवम्। अवगतं वा सर्वेभ्यः? अग्रे व्याकरणांशं कृत्वा समापयामः। क्षम्यताम्। अवेहि अवेहि वेद और धातु अहं न जानामि महोदय, किन्तु इट्स मध्यमपुरुष एकवचनम्। अर्थः कः? जानीहि। जानीहि, उत्तमम्। इ इति धातुः अव उपसर्गः लोट् लकारः अस्ति। ओके। जानीहि। माम् इति वयं जानीमः। किङ्करम्। किङ्करम् इस् किङ्करः अकारान्त पुल्लिङ्ग किङ्कर शब्द द्वितीया विभक्ति एकवचनम्। सेवकः सेवकम्। सेवकम्। अष्टमूर्तेः। अष्टमूर्तेः सो अष्टमूर्ति इकारान्त पुल्लिङ्ग अष्टमूर्ति शब्दः षष्ठी विभक्ति एकवचनम्। अर्थः अष्टमूर्तेः शिवस्य। अत्र मया लिखितमस्ति अष्टमूर्तयः के के इति। Why is it not showing? I put a comment here. अस्तु, अहं पुनः एकवारं लेखिष्यामि। शिवस्य अष्टमूर्तयः सन्ति। पृथिवी आकाशः यथा पञ्चभूतानि सन्ति। पञ्चभूतानि कानि? आकाश वायु जल अग्नि पृथ्वी। पृथिवी। तदनन्तरं जीवः षट्, ईश्वरः सप्त, एकः अन्यः मूर्तिः अपि अस्ति। एतत् मिलित्वा सर्वं शिवस्य रूपाणि सन्ति इति शिवपुराणे अस्ति। अतः शिवस्य अन्यनाम अस्ति अष्टमूर्ति। अहं लिखितवान् अत्र, कुत्र गच्छति इति अहं न जानामि, पुनः लेखिष्यामि। ओके, कुम्भोदरम्। सो इट्स कुम्भोदरः अकारान्त पुल्लिङ्ग कुम्भोदरम् द्वितीया विभक्ति एकवचनम्। तस्य नाम अस्ति। नाम नाम ओके, सिंहस्य नाम।
नाम नाम it's अव्ययमस्ति अव्ययम् निकुम्भमित्रम् इट्स् नपुंसकलिङ्गम् कारान्त नपुंसकलिङ्गं निकुम्भमित्रं द्वितीया विभक्ति एकवचनम् निकुम्भमित्र निकुम्भनाम्नः शिवगणस्य शुरुहृदम् सुहृदम् अस्तु अग्रे समासाः अस्ति सन्ति प्रश्नान् अपि सन्ति इदानीं कुर्मः वा अग्रिमसप्ताहे कुर्मः वा विचारे अग्रिमसप्ताहे वा अग्रिमसप्ताहे अस्तु क्षम्यतां किञ्चित् समयः जातः अस्तु अग्रिमसप्ताहे कुर्मः मङ्गलश्लोकं वदामि ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ